ॐ स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारिक्षो अरिष्टानेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ वायः पृथिव्यां वाया भूपायो दिव्यान्तरिक्षे वायोधाः वायसवतीः प्रादिशाः शान्तो महिलां ॐ विष्णोराराटामाशि विष्णोः श्रद्धेस्तो विष्णोः शिवराशि विष्णोर्ध्रुवोषि वैष्णवमाशि विष्णवीतवा ॐ अग्निर्देवता पातो देवता शौर्यो देवता चन्द्रमा देवता पशवो देवता रुद्रा देवता द्वितीया देवता मारुतो देवता विषवे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता ॐ सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवे नाति भवे भवस्वमां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकर्णाय नमो बलविकर्णाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्यो घोरेभ्यो घोर घोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो ॐ शिवो नामासि स्वधिष्ठे पिता नमस्ते अस्तु मामाह्यत्वं निवर्तयाम्यायुगे नाद्याय प्रजननाय रायसभोगाय सुप्रजास्वाय सुवीर्याय ॐ विषवाणि देव सविदुरितानि पराशुभ जगदान्तन्नाशुभ शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विषवे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि ॐ सर्वे कामा एकवेदानागुंसोदित्साम सर्वे कामी वैनमे तद्वेदानागुंरचेनाभिषिच्यते ॐ शान्तिः शान्तिः शान्तिः।